गतकारिकायां करणानां विभागः प्रतिपादितः, ततः बुद्धेः प्राधान्यं कथम् अस्मिन् विषये विस्तरेण सूचितं। सम्प्रति विशेषाणाम् अविशेषाणां च विषयाणां निरूपणं क्रियते। विशेषाः के अविशेषाः के अस्मिन् विषये पूर्वम् अस्माभिः ज्ञातं। तर्हि इदानीं कारिकां पश्यन्तु किमुच्यते। तन्मात्राणि अविशेषाः तेभ्यो भूतानि पञ्चपञ्चभ्यः। तन्मात्राण्यविशेषास्तेभ्यो भूतानि पञ्चपञ्चभ्यः। एते स्मृता विशेषाः शान्ता घोराश्च मूढाश्च। अर्थात अहंकारात् तन्मात्राणि उत्पद्यन्ते। अस्मिन् विषये तत्त्वमीमांसा प्रकरणे भवन्तः ज्ञातवन्तः। अहंकारात् यानि पञ्चतन्मात्राणि उत्पद्यन्ते तानि सूक्ष्माणि अविशेषाः। अविशेषाः सूक्ष्माः, विशेषाः स्थूलाः, स्थूलपदार्थाः इति पूर्वं सूचितमस्ति। तर्हि तन्मात्राणि सूक्ष्माणि भवन्ति, अतः तेषां संज्ञा अविशेषाः इति। अविशेषाः नाम सूक्ष्माणि। तेभ्यः पञ्चतन्मात्रेभ्यः शब्दस्पर्शरूपरसगन्धेभ्यः किमुत्पद्यते? पञ्चभ्यः पञ्चभूतानि भवन्ति। पञ्चमहाभूतानि भवन्तः जानन्ति। पृथ्वी अप तेजो वायव आकाश संज्ञानि पञ्चमहाभूतानि उत्पद्यन्ते। एतानि महाभूतानि एते विशेषाः। एते पञ्चमहाभूतपदार्थाः स्थूलाः कथिताः। तर्हि इदानीम् अत्र सरलः विषयः। तन्मात्राणि सूक्ष्माणि भवन्ति, तेषां संज्ञा अविशेषाः इति। तेभ्यः पञ्चमहाभूतानि जायन्ते, ते स्थूलाः भवन्ति, तेषां संज्ञा विशेषाः इति। इदानीम् अवगच्छन्तु मुख्यं किमुक्तम्। एते विशेषाः स्मृताः नाम कथिताः। अत्र एकः विषयः समाप्तः। द्वितीयः विषयः वर्तते, एते कीदृशाः भवन्ति? तर्हि उक्तं शान्ताः, घोराः, मूढाः। किमर्थं? यतोहि त्रिगुणानां प्रभावः अत्रापि दृश्यते। शान्ताः नाम सुखलक्षणाः, घोराः नाम दुःखलक्षणाः, मूढाः नाम मोहजनकाश्च भवन्ति इति। सूक्ष्मशब्दस्पर्शरूपरसगन्धात्मकेषु तन्मात्रेषु उपभोगयोग्यसुखदुःखमोहात्मकाः शान्तत्व घोरत्व मूढत्व धर्मस्वरूपाः विशेषाः नैव तिष्ठन्ति। यतोहि ते सूक्ष्मपदार्थाः, अतः तत्र शान्तत्वं न भवति, घोरत्वं न भवति, मूढत्वं न भवति। अतः तेषां स्वरूपं भिन्नं भवति। विशेषाणाम् उत्पत्तिविषये तु पूर्वं ज्ञातं, पुनरपि एकदा सूचयामि। शब्दतन्मात्रात् आकाशस्य उत्पत्तिः, शब्दस्पर्शाभ्यां वायोः, शब्दस्पर्शरूपतन्मात्रेभ्यः तेजसः उत्पत्तिः जायते, शब्दस्पर्शरूपरसतन्मात्रेभ्यः जलम् उत्पद्यते, शब्दस्पर्शरूपरसगन्धतन्मात्रेभ्यः पृथ्वी समुत्पद्यते। पश्यतु, सर्वत्र सर्वेपि गुणाः भवन्ति, सर्वेषां प्रभावः भवति, किन्तु प्राधान्येन व्यपदेशाः भवन्ति। पृथिव्यां गन्धस्य प्राधान्यं, जले तु रसस्य प्राधान्यं, किन्तु तत्र शब्दस्पर्शरूपमपि वर्तते। तथैव अन्यत्र आकाशे तु शब्दतन्मात्रम्। तर्हि एतावत् भवद्भिर्ज्ञातम्। एते पञ्चमहाभूताः विशेषाः कथ्यन्ते, स्थूलाः कथ्यन्ते। शान्ताः किमर्थं भवन्ति? सत्त्वप्रधानतया। सत्त्वबहुला महात्मानो योगिनो महर्षयश्च वास्तविकीं शान्तिम् आपन्नाः सुखकराः भवन्ति। केचन जडवर्गकोटिका घटपटादयो दधि दुग्धादयश्चापि सुखकराः भवन्ति। विश्वे ये केऽपि पदार्थाः वर्तन्ते,
तेषु केचन सुखकराः, केचन दुःखकराः, केचन मोहजनकाः एवं भवन्ति। तर्हि तत्र एवं न चिन्तयन्तु, यथा मया उक्तं महात्मनो योगिनः वास्तविकीं शान्तिं प्राप्तवन्तः, अतः ते सुखकराः भवन्ति। केचन तथा जडपदार्थाः अपि भवन्ति, मया उदाहरणं दत्तं घटपट दधि दुग्धम् इत्यादिकं, तेऽपि सुखात्मकाः भवन्ति, सात्विकाः भवन्ति। यतोहि किं पठितमासीत्, पुनः स्मरन्तु, त्रिगुणानां स्वरूपविषये अस्माभिः पठितमासीत्, सत्वं लघु प्रकाशकम् इष्टं। तर्हि ये प्रकाशकराः पदार्थाः यथा प्रदीपप्रभृतयः, लघुत्वधर्मावच्छिन्नाः वायुप्रभृतयः, एते सर्वेपि पदार्थाः कथं सन्ति, सुखात्मकाः, सुखकराः। इदानीं घोरपदार्थाः के भवन्ति, रजः प्रधानतया। केचित् मानवजातीयाः क्षत्रियादयः घोरत्ववन्तो भयङ्कराः भवन्ति। दुःखकराः ये पदार्थाः, यथा सपत्नी भवति चेत् दुःखं जायते, तर्हि सपत्न्यादयः दुःखकराः भवन्ति। चञ्चलाः पदार्थाः अचिरेणेव परिणामशीलाः भवन्ति, तेऽपि सर्वेपि कथं दुःखात्मकाः उच्यन्ते, घोराः कथ्यन्ते। इदानीं मूढाः के, तमोगुणप्रधानतया। केचित् पशुपक्ष्यादयः विशेषतो अज्ञानशीलाः मूढाः भवन्ति। पुनः तमोगुणस्य प्रभावेण किं भवति, विषादः भवति। तर्हि विषण्णाः विषादयुक्ताः, तत्र गुरुः इति तस्य लक्षणमुक्तमासीत्। तर्हि गुरुत्वशालिनः पाषाणादयः ये भवन्ति, तेऽपि मूढाः भवन्ति इति। अतः इत्थम् अस्माभिः दृष्टं यत् कथं पाञ्चभौतिकाः समस्तपदार्थाः प्रधानगौणभावेन शान्तघोरमूढाश्च भवन्ति। विशेषाः भिन्नभिन्नत्वेन पृथक् पृथक् रूपेण अनुभूयन्ते, अतः स्थूलाः। कोऽपि प्रश्नं कर्तुं शक्नोति यत् एते स्थूलाः किमर्थम्, एते सूक्ष्माः किमर्थं, सूक्ष्माणि किमर्थम् एतानि। तर्हि एवं प्रश्नः भवति चेत् एतत् अवगच्छन्तु, विशेषपदार्थाः ये भवन्ति ते पृथक् पृथक् अनुभूयन्ते, तेषां वयं ज्ञानं प्राप्तुं शक्नुमः, तान् ज्ञातुं शक्नुमः भिन्नभिन्नत्वेन। किन्तु अविशेषाः सूक्ष्माः भवन्ति, तथा न अनुभूयन्ते। चिन्तयन्तु, शब्दस्पर्शरूपरसगन्धं वयम् एवं पृथक् पृथक् द्रष्टुं शक्नुमः वा, न द्रष्टुं शक्नुमः। अतः तानि सूक्ष्माणि इति, अविशेषाः सूक्ष्माः एवं वयं वक्तुं शक्नुमः। किन्तु पाञ्चभौतिकपदार्थाः तु स्थूलाः भवन्ति, पुनश्च ते शान्ताः घोराः मूढाश्च भवन्ति। किमर्थं, त्रिगुणानां प्रभावात्। तर्हि एतावत् अवगतं स्यात्। संक्षेपेण हिन्द्या सूचयामि। यहाँ क्या बताया है, विशेष और अविशेष जो पदार्थ है उनके विषयों का निरूपण यहाँ किया गया है। आप यह पहले से ही जानते हैं कि जो पंचतन मात्राएं हैं, शब्द स्पर्श रूप रस गंध, ये कैसी हैं, सूक्ष्म हैं। इनकी संज्ञा क्या है, अविशेष। और इनकी विशेषता क्या है कि इन्हें हम अलग अलग नहीं देख सकते, इनका पृथक पृथक अनुभव नहीं कर सकते, इसीलिए ये सूक्ष्म कही जाती हैं। और इनसे जो उत्पन्न होने वाले पंच महाभूत हैं वे कैसे हैं, वे स्थूल हैं। और ये स्थूल भूत हमें पृथक पृथक अनुभव होते हैं, हम इन्हें पृथक पृथक देख सकते हैं, इनका अनुभव कर सकते हैं। और इनकी जो विशेष बात है वो है कि ये शांत, घोर और मूढ़, इन त्रिविध स्वभावों के होते हैं। कहीं कोई भाव प्रधान होता है, कहीं कोई भाव गौण होता है। तो पंचतन मात्राएं सूक्ष्म होती है, इसलिए इनमें उपभोग की योग्यता का भी अभाव होता है। इसीलिए भी ये जो है अविशेष इस संज्ञा से जानी जाती हैं। स्थूल भूतों के समान इनमें शांत, घोर और मूढ़ भावों का भी अभाव रहता है।
अब उत्पत्ति का भी क्रम मैंने आपको बताया था कि पंच तन्मात्राओं से किस प्रकार आकाश, वायु, तेज, जल और पृथ्वी उत्पन्न होते हैं, और इनसे जो कुछ निर्मित होता है उसमें उपभोग की योग्यता होती है और उसका हम पृथक पृथक अनुभव भी करते हैं। तो जो पंच महाभूत से निर्मित पदार्थ हैं और स्वयं पंचभूत जो हैं वे सुख, दुख और मोह स्वरूप वाले हैं। इनकी अनुभूति शांत, घोर और मूढ़ रूप में होती है, पृथक पृथक होती है, इसलिए इन्हें स्थूल कहा जाता है। तो आप विशेष या स्थूल और अविशेष या सूक्ष्म का अंतर अच्छे से समझ गए होंगे। जो स्थूल पंच महाभूत हैं उनकी प्रतीति स्पष्ट होती है और पंच तन्मात्राओं की पृथक पृथक प्रतीति स्पष्टतः नहीं होती, अतः वे सूक्ष्म हैं। इन्हीं पंच तन्मात्राओं से ये पांच भूत उत्पन्न हुए हैं। तो इस तरह से इसमें जो है वो सृष्टि का यह विषय ईश्वर कृष्ण ने अभिव्यक्त किया है। एतादृशमेव वर्णनं वयं वेदान्ते अपि पश्यामः, यत्र पञ्चीकरणसिद्धान्तविषये पठामः। तर्हि तेन सिद्धान्तेन सह अत्र साम्यमपि इदानीं दृश्यते। तर्हि एतावत् भवद्भिर्ज्ञातम्। अद्य अत्रैव स्थगयामि। श्वः अग्रे पश्यामः कः विषयः वर्तते। इदानीं लिङ्गशरीरस्य विषये अग्रे ज्ञास्यामः। लिङ्गशरीरं नाम सूक्ष्मशरीरम् इति। तर्हि अद्य अत्रैव समापयामः। धन्यवादाः।